श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सङ्घर्ष सञ्जातम् रज किमपि चिन्तितम् मुरभिल्मणिपादुके भवत्याः स्तुतिमा कर्णयताम् मया निबद्धा अवधीरयसीव मञ्जुनादैः अचमत्कारवचांसि दुर्जनानाम् विहितेष्वभिवादनेषु वेदैः गमनोदीरित गर्भरत्ननाद मधुरम् मधुवैरिपादरक्षे भवति प्रत्यभिवादनम् विधत्ते स्वरते किमिहैव रङ्गनाथो मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छसि देवि नूनमस्मान् मधुरैस्त्वम् मणिपादुके निनादैः अवरोधगतस्य रङ्गभक्तुः गुतिषु व्यञ्जितगर्भरत्ननाद प्रतिसल्लपसीव पादुके त्वम् कमलानूपुर मञ्जुषिञ्जिताना भिच्छरणारविन्दरूपम् महितानन्दमवाप्य पुरुषार्थम् अनघैर्मणिपादुके निनादैः अगमल्नाद इतीव गायसि त्वम् मधुवैरिपदाम्बुजम् भजन्ति मणिपादावनि मञ्जुषिञ्जिते पठसीव मुहुः स्वयम् प्रजाना अपरोपज्ञमरिष्टशान्तिमन्त्रम् श्रुतिभिः परमम् पदम् मुरारेः अनिदम् कारमनेव मित्युपात्तम् इदमित्तमिति प्रवेशि नूनम् मणिपादा मञ्जुभिः प्रणादैः मुनय प्रणिधानसन्निरुद्धे हृदि रङ्गेश्वर रत्नपादुके त्वाम् विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिम् तव प्रणादम् मधुरम् मणिपादुके प्रवृत्ते भवति रङ्गपतेर्विहारकाले अभयात्तदया समभ्युपेतानि अभिसंवादयतीव मञ्जुनादैः
श्रवसोर्मम पारणाम् दिशन्ति मणिपादावनि मञ्जुलैः प्रणारैः रमया क्षमया च दत्तहस्तम् समये रङ्गधुरीणमानयेताः अनुयाति नित्यममृतात्मिकाम् कलाम् तव रङ्गचन्द्रमणिपादुजम् कृतम् श्रवसा मुखेन परिभुज्य यक्षणात् अजरामरत्वमुपयान्ति साधवः परुषैरजस्रमसदामनर्तकैः परिवादपैषु न विगत्तनादिभिः मधुकैटभारि मणिपादुके मम श्रुतिदुष्कृतानि विनिवारय स्वनैः पादुके परिजनस्य दूरतः सूचयन्ति खलु तावकस्वनाः लीलया भुजगतल्पमुञ्जतः श्रीमदस्त्रिचतुरान् पदक्रमान् देवि दैत्यदमनाय सत्वरम् प्रस्थितस्य मणिपादुके प्रभोः विश्वमङ्गलविशेषसूचकम् शापुनम् भवति तावकम् ऋतम् तदा मम श्रुतौ देवि रङ्गपति रत्नपादुके विह्वलस्य भवदीयशिञ्जितम् स्वादुकर्णरसनारसायनम् अहमुपरि समस्तदेवतानाम् उपरि ममैष विभाति वासुदेवः तदिह परतरम् न किञ्चिदस्मात् इति वदसीव पदावनि प्रणादैः अवनद विबुधेन्द्रमौलिमाला मधुमदशिक्षितमन्धरप्रयात रथयसि परिरब्धशौरिपादा मणिकलहेन विजातजल्पितानि आस्थानेषु त्रिदशमहिता वत्तयित्वा विहारा स्थाने स्थाने निजपरिजनम् वारयित्वा यथार्हम् वासागारम् स्वयमुपसरन् पादुके मञ्जुनादा अपर्यङ्गान् न खलु भवतीम् रङ्गनाथो जघाति अन्तर्यस्तैः मणिभिरुदितम् पादुके रङ्गबन्धौ मन्दम् मन्दम् निहितचरणे मञ्जुलम् ते निनादम् पश्यन्त्यादिक्रमपरिणतेः प्राक्तनीम् ताम् पराया मन्ये मित्रा वरुणविषयात् उच्चरन्तीमवस्था Thank you.
प्रख्यातानां परिषदि सतां कारयित्वा प्रतिज्ञां प्रायेण त्वां प्रथित विभवां वर्णयन्ती मया त्वं पादन्यासक्रममनुगुणं प्राप्य रङ्गाधिराजात् पद्यारम्भान् गणयसि परम् पादुके स्वैर्निनादैः विष्णोरस्मिन् पदसरसिजे वृत्तिभेदैर्विचित्रैः ऐदम् पद्यम् निगमवचसा ऐककण्ठ्येन सिद्धम् इत्थम् पुंसामनिपुणधिया पादुके त्वम् तदेव स्पृष्ट्वा सत्यम् वदसि नियतम् मञ्जुनाशिञ्जितेन आम्नायैस्त्वामनिदर परैः स्तोतुमभ्युद्यतानाम् मध्ये भक्त्या मधुविजयिनः पादुके मोघभाजा शिक्षातत्त्वस्खलितवचसाम् शिक्षयस्येव पुंसाम् मात्रादीः स्वयमनुपदम् मञ्जुभिस्वैर्निनादैः लक्ष्मीकान्तम् कमपि तरुणम् रथ्यया निष्पतन्तम् रागाद्द्रष्टुम् त्वरितमनसाम् राजधानीवधूना प्रत्यादेशम् भजति मधुरैः पादुके चिञ्जितैस्ते चेदोहारि कुसुमधनुषः शिञ्जिनी मञ्जुनादः रङ्गाधीशे सह कमलया सादरं यायजूकैः सारं दिव्यं सवनः निशां भोक्तुम् आहूयमाने नेदीयोभिर्निगमवचसा नित्यमंह प्रतीपैः प्रत्यालापम् दिशति भवती पादुके शिञ्जिनैस्वैः उपास्य नूनम् मणिपादुके त्वाम् रङ्गेश पादाम्बुज राजहंसीम् प्रत्युः प्रजानाम् अलभन्त पूर्वम् मञ्जुस्वनम् वाहन राजहंसः अनादिमाया रजनीवशेन प्रस्वापभाजाम् प्रतिबोधनार्थाम् पश्यामि नित्योदितवासरस्य प्रभादनान्दीमिव पादुके त्वाम् शृणोतु रङ्गाधिपतिः प्रजाना आर्तध्वनिम् क्वापि समुज्जिगानम् इति मम त्वा मणिपादुके त्वम् मन्दप्रचारैः मृदुशिञ्जितसि अन्ते ममार्तिम्
शमयिष्यतस्त्वाम् अग्रेसराण्यापततो मुरारेः श्रमोपपल्लः शृणुयाम् भवत्याः शीतानि पदावनि सिञ्चितानि स्वादूनि रङ्गेश्वरपादरक्षे श्रोत्रैः पिबन्तस्तव सिञ्चितानि पचन्त्य विद्योपचितानशेषान् अन्तर्गतानात्मविदः कषायान् अवैमिगङ्गाधिपतेः सकाशात् अवेक्षमाणेषु जनेषु रक्षा उदारनादाम् मणिपादुके त्वाम् को नित्यनुज्ञाक्षरमुद्विरन्ति मधुद्विषस्वैरविहारहेतुः मञ्जुस्वनान् शिक्षयसीव मातः पर्यन्तभागोर्मणिपादरक्षे पद्माधरण्योः मणिनो पुराणि प्रास्तानिकेषु समयेषु समागतेषु प्राप्ता पदम् परिचितम् द्विजपुङ्गवेर पुष्णासिरङ्गनृपतेः मणिपादुके त्वम् पुण्याक घोषमिव गर्भमणिप्रणादैः आर्तध्वने रुचितमुत्तरमन्तकाले कर्णेषु मञ्जुनिनदेन करिष्यसीति वासम् भजन्ति कृतिनो मणिपादरक्षे पुण्येषु देवि पुलिनेषु मरुद्वृथायाः दौत्ये बलेर्विमथने शकटस्य भङ्गे यात्रोत्सवेषु च विभोः प्रतिपन्नसख्या वीरायितानि बिरुदोपहितानि नूनम् मञ्जुस्वनैः प्रथयसे मणिपादुके त्वम् प्रवृत्तमभिमाम् निगमस्तुताम् त्वाम् व्यासज्यमानकरणम् विषयेष्वजस्रम् अन्तर्मणिध्वनिभिरच्युतपादुके त्वम् सम्बोधयस्यनुकलम् सहजानुकम्पा देवस्य दानवरिपोर्मणिपादरक्षे प्रस्थानमङ्गलविधौ प्रतिपन्ननादाम् मा वैष्टसाधव इति स्वयमालयन्ती जारे जगत्त्रिदय रक्षण दीक्षिताम् त्वाम् स्वच्छन्द विभ्रमगतौ मणिपादुके त्वम् पादारविन्दमधिगम्य परस्य पुंसः गातस्वना प्रतिपदम् जपसीव सूक्तम् विद्रावणम् किमपि वैरिवरूथिनीनाम् रक्षार्थमाश्रितजनस्य समुद्दिघाने रङ्गेश्वरे शरदि शेषभुजङ्गतल्पात् नादास्तव श्रुतिसु
सुख मणिपाद रक्षे प्रस्थान शंख निदधाते प्रथमे भवन्ति नित्यं पदं गुरुहयोरिह गोपिकां त्वां गोपी जनप्रियतमो मणिपाद रक्षे सम्पन्न घोष विभवा गतिभिर्निजाभिः प्रीत्यैव न त्यजति रङ्गसमाश्रितोऽपि पदावनि विभोर्प्रणदाति हन्तुः प्रस्थानमङ्गलविधौ प्रथमोद्यतानि त्वच्छिञ्जितानि सपदि स्वयमारभन्ते कालोचितान् कनककाकलशङ्गनादान् आम्रेडितश्रुतिगणैः निनदैर्मणीनाम् आम् नायवेद्यमनुभावमभङ्कुरौ ते उद्गास्यत नियतमिच्छसि सामगानाम् स्थानप्रदानमिव शौरिपदावनि त्वम् मणिपादरक्षे त्वद्गर्भरत्नजनितो मधुरप्रणादः सन्दर्शनो सुखधिया पुरसुन्दरीणाम् सम्पद्यते श्रवणमोहनमन्त्रघोषः आकस्मिकेषु समयेषु अपवाद्यभृत्या अन्तःपुरम् विशति रङ्गपदौ सलीलम् व्यामोहनेन भवति सुदृशामधीते मञ्जुस्वरेण मदनोपनिषद्रहस्यम् यात्राविहारसमयेषु समुत्थितम् ते रङ्गाधिपस्य शरणावनि मञ्जुनादम् पर्याकुलेन्द्रिय मृगग्रहणाय पुंसा सम्मोहनम् शबरगीतमिव प्रदीमः दुहितुः नदराजकन्या या मातुरागमन सूचनमीहमाना मञ्जुप्रणादसुभगैः मणिपादुके त्वाम् अन्तर्युतामकृत यौतकरत्नखण्डैः नित्यम् विहारसमये निगमानुयातैः विक्षेपताण्डवित गर्भमणिप्रसूतैः नादैस्वयम् नरकमर्दनपादरक्षे नादावसाननिदयम् वदसीवनाथम् साधारणेषु युवयोः मणिपादरक्षे देवस्य दानवरिपोः त्रिषु विक्रमेषु अद्यापि शिञ्जितमिषादनुवर्तमानौ न्यूनाधिकत्वविषयम् कलकम् प्रतीमः प्रायः पदावनि विभोः प्रणयापराधे
मानग्रहं शमयितुं महिषी जनानाम् उच्चारयन्ति निनदैः तव गर्भरत्नानि उद्धातमक्षरमुपाश्रय भारतीनाम् अन्तश्चरेषु पवनेषु जितेष्वभिज्ञाः प्रत्यङ्मुखीम् परिणमय्यमनप्रवृत्तिम् आस्वादयन्ति सरसं मणिपादरक्षे नादावसानसमये भवति निनादम् दाक्षिण्यमत्र नियतम् नियता सुधास्मिन् नित्युद्गतो नियतमच्युतपादरक्षे प्रत्येकसंश्रितपदस्तुतये भवत्योः सङ्घर्षवाद इव मध्यमणिप्रणाद सञ्चारकेलिकलकायिदगर्भरत्ना सांसिद्धिकम् सकलजन्तुषु सार्वभौमम् रक्षार्थिनाम् प्रथयसीव पदावनि त्वम् रङ्गेश्वरस्य निरवग्रगमानृशंस्यम् प्राप्तुम् परम् पुरिषयम् पुरुषम् मुनीना अभ्यस्यतामनुदिनम् प्रणवम् त्रिमात्रम् श्रीरङ्गराजचरणावनि शिञ्जितम् ते शङ्खे समुन्नयनसाम् अविशेषघोषम् नित्यम् समाहितधियाम् उपदर्शयन्ति नागेशयम् किमपि धाम निजोर्ध्वभागे कृत्कर्णिकामनुगता मणिपादुके त्वम् मञ्जुस्वना स्फुरसि वाग्भ्रमरी परेव मानेषु दानवरिपोः मणिपादरक्षे त्वामाश्रितेषु निगमेष्वधीरितेषु मञ्जुस्वनैर्वदसि मैवमितेव मातः वेलाम् निलङ्घयिषतो मनुजान्निरोधुम् कातरतया करणव्यपाये रङ्गोपशल्यशयितेषु जनेष्वलक्ष्यम् आसीदसि त्वरितमस्खलितानुकम्प मातेव मञ्जुनिनदा मणिपादुके त्वम् बास्वत्सुवर्णवपुषाम् मणिपादरक्षे
पद्मासखाय पद पद्मविभूषणानां मञ्जीरसिञ्जित विकल्पित मञ्जुनाद मञ्जूषिकेव भवति निगमान्तवाचाम् रङ्गेश पादकमलात् त्वदधीनवृत्तेः अन्येषु केषुचित् अलक्ष्यमनन्यवेद्यम् आम्नाय गूढम् अबहिर्मणिभिर्पणद्भिः नेदीयसाम् प्रथयसीव निजानुभावम् कालोभवन्नकरणाद्यय निर्विचेष्टे जातश्रमे मयि जनार्दन पादरक्षे आश्वासनाय पुरतः प्रसरन्तु मातः वार्ताः रास्तवरवाः शमितार्थयो मे संरक्षणाय समये जगतां त्रयाणां यात्रा सुरंग नृपतेः उपतस्तु शिशु संपत्यते श्रुतिसुभैः मणिपादरक्षे मंगल्य सुक्तिरनघ तव मञ्जुनादैः गर्भोपलैर्गमन वेगवशाद्विलोलैः वाचालिता मधुभिदो मणिपादुके त्वम् प्रस्तौषि भावित धियाम् पथि देवयाने प्रस्थानमङ्गलमृदङ्गविशेषघोषम् पर्यङ्गमाश्रितवतो मणिपादुके त्वम् पादम् विहाय परिकल्पितमौनमुद्रा श्रोतुम् प्रभोरवसरम् विशसीव मातः नाभि सरोजशयितार्भक सामगीतिम् भोगाय देवि भवति मणिपादरक्षे पद्मासखाय मधिरोप्य भुजङ्गतल्पे विश्वस्य गुप्तिमधिकृत्य विकारहीना वाचं यमा किमपि चिन्तयतीव कार्यम् नित्यप्रबोध सुभगे पुरुषे परस्मिन् निद्रामुपेयुषि तदेकविकारशीला मञ्जुस्वनम् विजगति मणिपादुके त्वम् संवेशमिच्छसि परम् चरणान्तिकस्ता लास्यम् विहाय किमपि स्थितमाश्रयन्ति रङ्गेश्वरेण सहिता मणिमण्डपेषु मञ्जुस्वनेषु विरतेष्वपि विश्वमेतत् मौनेन कल्त भवति मुखरीकरोति विस्मापितेव भवती
मणिपादरक्षे वैलोचनेर्वितरणेन तथा विधेन एतावतालमिति देवि गृहीतपादा नाथम् त्रिविक्रमम् अवारयते वनादैः सामानिरङ्गनृपतिः सरसम् च गीतम् लीलागतेषु विनिवारयति स्वतन्त्रः श्रोतुम् तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चन पदावनि सिञ्जितानि तत्तादृशीम् प्रथयदा रुचिराम् स्वरेखाम् वर्णाधिकेन मधुसूदन पादरक्षे वश्यन्ति चित्तनिकषे विनिवेश सन्तो मञ्जुस्वरेण तव नैगमिकम् सुवर्णम् मुग्धस्य हन्त भवतीम् स्तुवतो ममैतानि आकर्ण्य नूनमयता यथ जतल्पितानि इत्थम् वद त्वमिति शिक्षयितुम् प्रणादान् मञ्जूनुदीरयसि माधव पादुके त्वम् आदौ सहस्रमिति यत्सहसामयोक्तम् तुष्टुषतादिरवधिम् महिमार्णवम् ते आम्रेडयस्यत किमेतत् अमृष्यमाण मञ्जुस्वनेन मधुजित् मणिपादुके त्वम् परिमित परिबर्हम् पादुके सञ्चरिष्णौ त्वयि विनिहित पादे लीलया रङ्गनाथे नियमयति विपञ्ची नित्यमेकान्तसेवी निशमयितुमुदारान् नारदस्ते निनादान् विकरति विशिखायाम् रङ्गनाथे सलीलम् गमनवश विलोलैः गर्भरत्नैर्पणन्त्याग मणिवलय निनादैः मञ्जुलैस्ते दिशन्ति प्रतिवचनमुदारम् पादुके पौरनार्यः अनुकृत सवनीय स्तोत्र शस्त्राम् निनादैः अनुगत निगमाम् त्वामास्थितो रङ्गनाथः अनितर विबुधार्हम् हव्यमास्वादयिष्यन् विशति चरण रक्षे यज्ञवाटम् द्विजाना चरणकमलमेतद् रङ्गनाथस्य नित्यम् शरणमिति जनानाम् दर्शयन्ति यदा
प्रतिपदमपि कृत्यम् पादुके स्वानुभावात् अनुवदति परम् ते नादमाम्नाय पङ्क्तिः रहित भुजगतल्पे त्वत्सनाथे प्रजाना प्रतिभय शमनाय प्रस्थिते रङ्गनाथे प्रथममुदयमानः पादुके तूर्यघोषात् प्रतिफलति निनादः पञ्चजन्ये त्वदीयः तनुस्त्वम् संहिताम् यामपश्यथ श्रुतिपरिषदि तस्याः सौरभम् योजयन्ति हरिचरणसरोजा आमोदसम्मोदितायाः प्रतिपदरमणीयाः पादुके ते निनादाः दनुतनयनिगन्तुः जैत्रयात्रानुकूले शरदुपगमकाले सह्यजामापतन्ति श्रुतिमधुरमुदारम् शिक्षितुम् ते निनादम् परिकृतनिजवासाः पादुके राजहंसाः विहरणसमयेषु प्रत्यगम् रङ्गमर्तुः चरणनखमयूकैः सोत्तरीया विशुद्धैः परिणमयसि नादम् पादुके गर्भरत्नैः दमयितुमिव शिष्यान् दीर्घिका राजहंसान् परिषदि विरतायाम् पादुके रङ्गमर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान् मणिनिकरसमुद्यते मञ्जुनादापदेशात् अभिलपसि यथार्थम् नूनमालोकशब्दम् गुरुजननियतम् तद्गोपिकानाम् सहस्रम् दिनकरकनयायाः सैकते दिव्यगोपः वशमनयदयत्नात् वंशनादानुयातैः तव खलु पदरक्षे तादृशैर्मञ्जुनादैः पदविनिवेशात् निर्विशेष प्रचारान् परिणमयति भक्तान् रङ्गनाथो यथा माम् इति विहरणकाले मञ्जुषिञ्जाविशेषैः हितमुपदिशसीव प्राणिनाम् पादुके त्वम् अयमयमिति तैस्तैः कल्पिता नद्वभेदान् प्रतिपदमवलोक्य प्राणिनाम् व्याकुलानाम् चटुलमणिकलापैः शौरिपादावनि त्वम्
मुखरयसि विकारैः मुक्तिघण्टापथाग्र्यम्। पदकमलमुदारम् दर्शयन्ति मुरारेः कलमधुरनिनादा गर्भरत्नैर्विलोलैः विषम विषय तृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनम् पादुके मानसानि। मधुरिपुपदरक्षे मन्दबुद्धौ मयित्वा अनवधिमहिमानम् त्वत्प्रसादात् सुवाने मणिनिकरसमुत्तैः मञ्जुनादैर्कवीनाम् उपरमयसि तास्तान् नूनमुत्सेतवादान्। शरणमुपगते त्वाम् शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धम् त्यक्तु कामे विमोहात् प्रचलितमणिजाल व्यञ्जितैः शिञ्जितैः स्वैः अलमलमिति नूनम् वारयस्यादरेण। विकलकरणवृत्तौ विह्वलाङ्गे विलक्षम् विलपति मयि मोहात् बिभ्रति शौरिपादम् परिसरमधिगन्तुम् पश्य पादावनि त्वम् प्रतिभयमखिलम् मे वत्सयन्ति विनादैः। करणविगमकाले कालहुङ्कारशङ्की द्रुतपदमुपगच्छन् दत्तहस्तप्रियाभ्याम् परिणमयतु कर्णे रङ्गनाथ स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम्। कमलवनसखीन्ता कौमुदीमुद्वहन्तम् सविधमुपनयन्ति तादृशम् रङ्गचन्द्रम् प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः शिञ्जितैः स्वैः प्रशमयतु भयम् नः पश्चिमश्वासकाले रहसि विकरणम् ते रङ्गनाथेन सार्धम् नियतमनुविधत्ते पादुके यन्निनादो निखिल भुवन रक्षा घोषणा घोषलीला। त्रिकविनिहितहस्तम् चिन्तयित्वा कृतान्तम् गतवति हृदि मोहम् गच्छता जीवितेन परिकलयतु बोधम् पादुके शिञ्जितम् ते त्वरयितुमिव सज्जम् त्वद्विधेयम् मुकुन्दम्। संवित्तेः उपनिषत् उपोद्गारवचनम् तव श्रावम् श्रावम् श्रुतिसुभगमन्तर्मणिरवम् विजृम्भन्ते नूनम्
मधुमथन पादावनि मम द्रवीभूत द्राक्ष मधुरि मधुरीण फणितय विलासैर्क्रीडन्तो निखिल जन चेतांसि विविध विकारास्ते रङ्गक्षिति रवण पादावनि मुकुः विगाहन्ताम् अन्तर्मम विलुटदन्तर्मणि शिरा खलात्कार व्याज शरद मृतदारादमनयक श्रुतिश्रेणीस्थेय श्रुतिसुभग शिञ्जा मुखरिता भजे मत्वा पद्मारमण चरणत्रायिणि परम् न मुद्रा निद्राण द्रविण गण विश्राण दशा विशालाहङ्कारम् कमपि घन हूंकार परुषम् तवैतत् श्रीरङ्गक्षितिपति पदत्रायिणि नृणाम् भवत्यागश्चिन्ता रणरणकभङ्गाय रणितम् शरीरे स्वम् भावम् प्रथयति यदा कर्णनवशात् ननः कर्णे भावि यममहिष घण्टा घणघणः परित्रस्ताः पुण्यद्रवपतन वेगात् प्रथमतः शरद्भिः श्रीरङ्गक्षितिरवण पादावनि तदा विदामासुर्देव बलिमथन संरम्भमरघैः प्रणादैस्ते सद्यः पदकमल विक्रान्ति पिशुनैः पदेषु किम् नियमयसि अष्टौ दिशामीश्वरान् स्वैरालापकथाः प्रवर्तयसि किम् त्रय्या सखासीनया रङ्गेशस्य समस्तलोकमहितम् प्राप्ता पदाम्भोरुहम् महामहिषीरिति मामुदीरयसि वा मञ्जुस्वरैः पादुके रङ्गे देवि रथाङ्गपाणि चरण स्वच्छन्दलीला सस्वी स्तोकस्पन्दित रम्य विभ्रम गति प्रस्थावकम् तावकम् कालोपागत काल किङ्कर चहुः हुङ्कार पारम्परि दुर्वार प्रतिभावदूकम् अनघम् श्रोष्यामि शिञ्जारवम् त्वच्छिञ्जारव शर्करारस सदा स्वादात् सदा उन्मदा मातर्माधव पादुके बहुविधा प्रायः श्रुतिर्मुह्यते सारा सारसकृत् विमर्शर परिम्लानाक्षर ग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयाम्यहम् अतस्त्रासत्र पावर्जितः तवाम्ब किल खेलता गतिवशेन गर्भाश्मनाम् रमा रमण पादुके किमपि मञ्जुभिः शिञ्जितैः पदस्तुतिविधायि
मदनुभाव सिद्धान्तिभिः सयुज्य कलरायितम् श्रुतिशतम् समापद्यते। क्षिपति मणिपादरक्षे नादैर्नूनम् समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्ष प्रतिक्षण विलम्बम्। शौरे शृङ्गारचेष्टानाम् प्रसूतिम् पादुकाम् भजे यामेष भुङ्क्ते शुद्धान्तात् पूर्वम् पश्चादभिप्रभुः। प्रणतत्रिदशेन्द्रमौलिमाला मकरन्दार्द्रपरागपङ्किलेन अनुलिम्पति पादुके स्वयम् त्वामनुरूपेण पदेन रङ्गनाथः। अवदात हिमांशुकानुषक्तम् पदरक्षे त्वयि रङ्गिणः कदाचित् किमपि स्थितमद्वितीयमाल्यम् विरलावस्थितमौक्तिकम् स्मरामि। असहाय गृहीतरङ्गनाथाम् अवरोधाङ्गणसिन्नि पादुके त्वाम् सुदृशस्वयमर्चयन्ति दूरात् अवतम् सोत्पलवासितैरपाङ्गैः। निर्विश्यमानमपि नूतन सन्निवेशम् कैवल्यकल्पित विभूषणकाय कान्तिम् कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गार नित्यरसिकम् मणिपादरक्षे। निद्रायितस्य कमितुर्मणिपादुके त्वम् पर्यङ्किका परिसरम् प्रतिपद्यमाना श्वासानिलप्रचलितेन भजस्य भीष्णम् नाभी सरोजरजसानवमङ्गरागम्। शयितवति रजन्याम् पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरम् वर्तसे त्वम् फणिपतिशयनीयादुत्थितस्य प्रभाते। प्रथमनयनपातम् पावनम् प्राप्तु कामा चरणकमलसङ्गाद्रङ्गनाथस्य नित्यम् निगमपरिमलम् त्वम् पादुके निर्वमन्ति। नियतमतिशयानावर्तसे सावरोधम् हृदयमधिवसन्तीम् मालिकाम् वैजयन्तीम्। उपनिषदबलाभिर्नित्यमुत्तम् सनीयम् किमपि जलधिकन्या हस्तसंवाहनार्हम्। तव तु चरणरक्षे देवि लीलारविन्दम् चरणसरसिजम् तच्चारुचाणूरहन्तुः। अखिलान्तःपुरवारेषु अनेकवारम् पदावनि स्वैरम् अनुभवति रङ्गनाथो विहार विक्रान्ति सहचरीम् भवती।